त्रैलोक्यमोहनकवचम् गणपतिध्यानम् शुक्लाम्भरदरम् विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये श्रीमहागणाधिपतये नमः गुरुध्यानम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः शिवादिगुरुभ्यो नमः अथ त्रैलोक्यमोहनकवचम् ओ। श्रीदेव्युवाचाम् श्रीमत्त्रिपुरसुन्दर्याम् या या विद्याः सुदुर्लभाः कृपया कथिताः सर्वाः श्रुताश्चाधिगता मया प्राणनाताधुना ब्रूहि कवचम् मन्त्रविग्रहम् त्रैलोक्यमोहनं चेति नामतः कथितं पुरा इदानीम् श्रोतुमिच्छामि सर्वार्थकवचं स्फुटम् ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि सुन्दरी प्राणवल्लभे त्रैलोक्यमोहनं नाम सर्वविध्यौघविग्रहम् यद्धृत्वा विष्णुः निर्जघानमुहुर्मुहुः सृष्टिम् वितनुते ब्रह्मा यद्धृत्वा पठनाध्यतः संहर्ताहम् यतो देवी देवेशो वासवो यतः धनाधिपः कुबेरोऽपि यतः सर्वे दिगीश्वराः न देयम् यतशिष्येभ्यो देयं शिष्येभ्य एव च अभक्तेभ्योऽपि पुत्रेभ्यो दत्त्वा मृत्युमवाप्नुयात् श्रीमत्त्रिपुरसुन्दर्याः कवचस्य ऋषिः शिवः छन्दो विराट् देवता च श्रीमत्त्रिपुरसुन्दरी धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः शिरोमे वाग्भवम् पातु कये कयेयीलह्रीं रूपकम् हसकलह्रीं ललाटम् पातु कामेश्वरी मम हक दृशौ मे पातु कामेश्वरी सदा कह ऐं लह्रीं श्रुतिमे सदा पातु तुरीयकम् हकलसह्रीं पञ्चमं पातु जिह्वां च पञ्चमीं कयेयीलह्रीं हसकलह्रीं हकहलह्रीं कह ऐं लह्रीं हकलसह्रीम् वदनं सदा पातु पञ्चकूटातु पञ्चमी कयेयीलह्रीं घ्राणं मे पातु वाग्भवसमुज्ञकं हसकहलह्रीं कण्ठं पातु कामेशसमुज्ञकम् सकलह्रीं शक्तिकूटं स्कन्धौ पातु सदा मम कयेयीलह्रीं हसकहलह्रीं सकलह्रीं मे कामेनोपासिता विद्या कक्षदेशे सदावतु क्लीं ह्रीं श्रीं ऐं सौः ॐ ह्रीं श्रीं ऐं क्लीं सौः श्रीं ह्रीं क्लीं ऐं सौः कामादिषोडशी पातु भुजौ त्रिपुरसुन्दरी ॐ क्लीं ह्रीं श्रीं ऐं क्लीं सौः श्रीं ह्रीं क्लीं स्त्रीं ऐं क्रौं क्रीं श्रीं हुं तारादिषोडशी पातु मणिबन्धद्वयं मम श्रीं ह्रीं क्लीं ऐं सौः ॐ ह्रीं श्रीं ऐं क्लीं सौः सौः ऐं क्लीं ह्रीं श्रीं रमादिषोडशी पातु करौ त्रिपुरसुन्दरी ह्रीं ह्जौः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः स्त्रीं क्रोम ऐं ह्रीं हूं हूं श्रीं मायादिषोडशीख्याता हृदयं परिरक्षतु ऐं ह्रीं श्रीं क्लीं सौः ऐं क्लीं सौः सौः क्लीं ऐं सौः क्लीं श्रीं ह्रीं ऐं वागादिषोडशी पातु स्तनौ मे सुन्दरी परां कये श्रीं हसकलह्रीं क्लीं हसकहलह्रीं सौः सकलह्रीं नखवर्णा पार्श्वौ पातु अपराजिताम् ह्रीं ह्जौं स्हौं ह्रीं सुहौं ह्जौं क्लीं हसकहलह्रीं ह्रीं ह्रीं सौः सौः ह ह सकहलह्रीं क्लीं ह्जौ स्ं ह्रीं स्ौं ह्जौं ह्रीं मे सुन्दरीयं समाख्यात महापुरुषपूजितां महागुह्यस्वरूपा च केवलानन्दचिन्मयी एकत्रिंशद्वर्णरूपाम् कटिदेशं सदावतु हसकलह्रीं मे पृष्टम् कूटं वाग्भवसमज्ञकम् हसकहलह्रीं कुक्षिं कामकूटं सदावतु वक्षस्थलं, शक्तिकूटम् सकलह्रीं सदावतु हसकलह्रीं हसकहलह्रीं सकलह्रीं मे लोपामुद्रापञ्चदशी मध्यदेशं सदावतु कहयेयीलह्रीं नाभिम् हकयेलह्रीं कटिं सक्थिनी मे सदा पातु सकये ईलह्रीं सदाम् कहये हकये यीलह्रीं हकयेयीलह्रीं सकयेयीलह्रीं मे मानवी विद्या सर्वतः परिरक्षतु सः कयेयीलह्रीं मे युग्मं सदावतु सः कहये यीलह्रीं गुह्यं पातु सदा ममाम् हसकये ईलह्रीं तु जानुनी पातु मे सदा सहकये ईलह्रीं सहकहयेलह्रीं हसकये ईलह्रीं मम जलजे भयसङ्घाते सर्वतः परिरक्षतु हसकये ईलह्रीं मे गुल्फयुग्मम् सदावतु हसकः ये ईलह्रीं पादौ पातु सदा ममाम् सहकयेलह्रीं मे प्रपदौ पातु सर्वदा हसकये ईलह्रीं हसकहे ईलह्रीं सहकयेलह्रीं सदा कुबेरेण प्रपूजिता द्वाविंशत् त्यक्षरी विद्या सर्वाङ्गम् मे सदावतु कयेयीलह्रीम् प्राच्याम् त्रिपुरा परिरक्षतु हसकहलह्रीं पातु वन्निकोणे निरन्तरम् सहसकलह्रीम् याम्याम याम् पातु सर्वसिद्धिदाम् कयेयीलह्रीं हसकहलह्रीं सहसकलह्रीं विद्यागस्त्यसेव्या च चक्रस्था मां सदावतु सयेयीलह्रीं च नित्यम् नैऋत्याम् मां सदावतु सह कहलह्रीम् पातु प्रतीच्याम्मे द्वितीयकम् सकलह्रीं तु वायव्ये सदा मां परिरक्षतु सयेयीलह्रीं सहकहलह्रीं सकलह्रीं तु नन्द्याराधितविध्येयं सर्वाङ्गं मे सदावतु हसकलह्रीं वायव्ये सहकलह्रीं उत्तरे సకహల హ్రీం ఈశాన్య సుందరీ పాం సదా హసకల హ్రీం హ్రీం సకహల హ్రీం మాం ఊర్ధ్వం రక్ష నిత్యం సూర్యపూజ్య మహోదయా కయేయీల హ్రీం హసకహల హ్రీం సకల హ్రీం మే सर्वाङ्गम् वै शक्रपूज्या सततम् परिरक्षतु कयेयीलह्रीं हकहलह्रीं हसकलह्रीं च ब्रह्माणी सदा सदापयत् श्रीमत्त्रिपुरसुन्दरी हसकलह्रीं हसकहलह्रीं सकलह्रीं च हसकलहसक सकलह्रीं शाङ्करी चतुष्कूटा महाविद्या पातालेमां सदावतु हसकलह्रीम् आधारम् हसकहलह्रीं लिङ्गे सकलह्रीं पातुनाभिम् सहकलह्रीं हृदये सह कहलह्रीं कण्ठम् सह सकलह्रीं नाभ्याम् हसकलह्रीं हसकहलह्रीं सकलह्रीं सहकलह्रीं सहकहलह्रीं सहसकलह्रीं मनोभवा सदा पातु रससङ्ख्या महाप्रभा षट्कूटा वैष्णवी विद्या पातु मां सुन्दरी पराम् कयेयीलह्रीम् हसकहलह्रीं सकलह्रीं च दुर्वाससा प्रपूज्या माम् दिक्षु विद्या सदावतु कहयेयीलह्रीम् हलये ईलह्रीम् सकयेयीलह्रीम् क्रोधेन पूजिता देवी विदिक्षु परिरक्षतु हसकलह्रीं हसकहलह्रीं सकलह्रीं महाज्ञानमयी विद्याम् सदावतु श्रीं ह्रीं क्लीं ऐं सौः ॐ ह्रीं श्रीं ऐं क्लीं सौः सौः ऐं क्लीं ह्रीं श्रीं सर्वाङ्गम्मे सदा पातु बीजरूपा च षोडशी मतान्तरे श्रीं ह्रीं क्लीं ऐं सौः ॐ ह्रीं श्रीं कयेयीलह्रीं हसकहलह्रीं सकलह्रीं सौः ऐं क्लीं ह्रीं श्रीं सर्वाङ्गम्मे सदा पातु पूर्णरूपा तु षोडशी ॐ क्लीं ह्रीं श्रीं ऐं क्लीं सौः कयेयीलह्रीं हसकहलह्रीं सकलह्रीं स्त्रीं ऐं क्रों क्रीं ईं हुं महादेवी श्री श्रीमहाषोडशी पूर्णाप्रथिता भुवनत्रये ज्ञानेन मृत्युशमने शिरस्था सर्वतोऽवतु महा पूर्णा, महादेवेन पूजिता यस्या विज्ञानमात्रेण मृत्योर्मृत्युर्भवेत्स्वयम् ऐं कये लह्रीं क्लीं हसकहलह्रीम् सौः सकलह्रीम् सोऽहं हौं हंसः ह्रीं सकलह्रीं सौः हसकहलह्रीं क्लीं कयेयी लह्रीं ऐं ब्रह्मस्वरूपिणी अष्टादशाक्षरी विद्या परमानन्दचिद्घनाम् नेत्रवेदात्मकैर्वर्णैः युता माम् सर्वतोऽवतु इति ते कथितम् देवि ब्रह्मविद्याकलेबरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम् सप्तकोटिमहाविद्याः तन्त्रेषु कथितः प्रिये याश्च विद्याः सुगोपिताः बहुनात्र किमुक्तेन श्रीमहाषोडशी प्रकाशिता मया देवी याम् पृच्छसि पुनः पुनः महाविद्यामयम् ब्रह्मकवचम् मुन्मुखोदितम् गुरुम् अभ्यर्च्य विधिवत् कवचम् प्रपटेत् ततः देवीम् अभ्यर्च्य विधिवत् पुरश्चर्याम् समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशम् हवनाधिकम् ततः सुसिद्धकवचः पुण्यात्मा मदनोपमः मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्याम् विना ततः वक्रे तस्य कमला निश्चला गृहे पुष्पाञ्जल्यष्टकम् दत्त्वा मूलेनैव पठेत् सकृत् दशवर्षसहस्राणाम् पूजायाः फलमाप्नुयात् आत्मानम् तन्मयम् कृत्वा यः पठेत्कवचम् परम् यम् यम् पश्यति वै तस्य दासो भवेद्ध्रुवम् विलिख्य भूर्जे घुटिकां। स्वर्णस्थां धारयेद्य कण्ठे वा यदि वा बाहौ स कुर्याद्दासवज्जगत् त्रिलोकीम् क्षोभयत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि महास्त्रादीनि पार्वती माल्यानि कुसुमानीव सुखदानि भवन्ति हि इदं कवचमज्ञात्वा यो जपेत् सुन्दरीम् पराम् प्रजत्वापि तस्य विद्या न सिद्ध्यति सशस्त्रघातमाप्नोति सोचिरान्मृत्युमाप्नुयात् इदमेव परम् यस्मात् भुक्तिमुक्तिप्रदायकम् तस्मात् सर्वप्रयत्नेन पठनीयम् मुमुक्षुभिः भूवेश्मघत्रिवृतषोडश नागचक्रदिग्युग्मवस्वनलकोणगबिन्दुमध्ये सिंहासनोपरिगतारकपीठमध्ये रोत्फुल्लपद्मनिलयाम् त्रिपुराम्बजेहम् ओ इति रुद्रयामळे गौरीश्वरसंवादे श्रीराजराजेश्वरी श्रीमहात्रिपुरसुन्दर्याः त्रैलोक्यमोहनाख्यकवचम् ओ अस्य कवचस्य तूत्कीलनम् ओम् हसकल ह्रीं ह्रीं सकलह्रीम् क्लीं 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 श्रीं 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 क्रीं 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 रुद्रसूच्यग्रेण मूलविद्या शापम् उत्कीलयोत्कीलय स्वाहा ॐ प्रार्थना यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देवी नारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। ओ